अथ पञ्चमोऽध्यायः मङ्गलाचरणं शिष्टाचारात् फलदर्शनात् श्रुतितश्चेति नेश्वराधिष्ठिते फलनिष्पत्तिः कर्मणा तत्सिद्धेः स्वोपकाराद्दधिष्ठानं लोकवत् लौकिकेश्वरवदितरथा पारिभाषिको वा न रागाद्रिते तत्सिद्धिः प्रतिनियतकारणत्वात् तद्योगेऽपि न नित्यमुक्तः प्रधानशक्तियोगाच्चेत् सङ्गापत्तिः सत्ता मात्राच्चेत् सर्वैश्वर्यम् प्रमाणाभावान्न तत्सिद्धिः सम्बन्धाभावान्नानुमानम् श्रुतिरपि प्रधानकार्यत्वस्य न विद्याशक्तियोगो निस्सङ्गस्य तद्योगे तत्सिद्धावन्योऽन्याश्रयत्वम् न बीजाङ्कुरवत्सादिसंसारश्रुतेः विद्यातोऽन्यत्वे ब्रह्मबाधप्रसङ्ग अबाधे नैष्फल्यं विद्याबाध्यत्वे जगतोऽप्येवं तदरूपत्वे सादित्वं न धर्मापलापः प्रकृतिकार्यवैचित्र्यात् श्रुतिलिङ्गादिभिस्तत्सिद्धिः न नियमः प्रमाणान्तरावकाशात् उभयत्राप्येवम् अर्थात् सिद्धिश्चेत् समानमुभयोः अन्तः करणधर्मत्वं धर्मादीनां गुणादीनां च नात्यन्तबाधः पञ्चावयवयोगात् सुखसंवित्तिः न सकृद्ग्रहणात् सम्बन्धसिद्धिः नियतधर्मसाहित्यमुभयोरेकतरस्य वा व्याप्तिः न तत्त्वान्तरं वस्तुकल्पनाप्रसक्तेः निजशक्त्युद्भवमित्याचार्याः आधेयशक्तियोग इति पञ्चशिखः न स्वरूपशक्तिनियमः पुनरवादप्रसक्तेः विशेषणानर्थ्यक्यः प्रसक्तेः पल्लवादिषु अनुपपत्तेश्च आधेयशक्तिसिद्धौ निजशक्तियोगः समानन्यायात् वाच्यवाचकभावः सम्बन्धः शब्दार्थयोः त्रिभिः सम्बन्धसिद्धिः न कार्ये नियम उभयथा दर्शनात् लोके व्युत्पन्नस्य वेदार्थप्रतीतिः न त्रिभिरपौरुषेयत्वाद्वेदस्य तदर्थस्याप्यतीन्द्रियत्वात् न यज्ञादेः स्वरूपतो धर्मत्वं वैशिष्ट्यात् निजशक्तिर्व्युत्पत्त्या व्यवच्छिद्यते योग्या योग्येषु प्रतीतिजनकत्वात् तत्सिद्धिः न नित्यत्वं वेदानां कार्यत्वश्रुतेः न पौरुषेयत्वं तत्कर्तुः पुरुषस्याभावात् न मुक्तामुक्तयोरयोग्यत्वात् न पौरुषेयत्वान्नित्यत्वम् अङ्कुरादिवात्
तेषाम् अपि तद्योगे दृष्टबाधादि प्रसक्तिः यस्मिन्न दृष्टेऽपि कृतबुद्धिरुपजायते तत्पौरुषेयम् निजशक्त्यभिव्यक्तेः स्वतः प्रामाण्यम् न सतः ख्यानं नृसिंहवत् न सतो बाधदर्शनात् न निर्वचनीयस्य तदभावात् नान्यथा ख्यातिः स्ववचो व्याघातात् सदसत्ख्यातिर्बाधा बाधात् नाद्वैतमात्मनो लिंगात् तद्भेद प्रतीतेः नानात्मनापि प्रत्यक्षबाधात् नोभाभ्यां तेनैव अन्यपरत्वम् अविवेकानां तत्र नात्मा विद्या नोभयं जगदुपादानकारणं निस्संगत्वात् नैकस्यानन्दचिदरूपत्वे द्वयोरभेदात् दुःखनिवृतेर्गौणः विमुक्तिप्रशंसामन्दानां न व्यापकत्वं मनसः करणत्वादिन्द्रियत्वाद्वा वास्यादिवच्चक्षुरादिवत् सक्रियत्वाद्गतिश्रुतेः न निर्भागत्वं तद्योगात् घटवत् प्रकृतिपुरुषयोरन्यत् सर्वम् अनित्यम् न भागलाभो भोगिनो निर्भागत्वश्रुतेः नानन्दादिभिव्यक्तिर्मुक्तिर्निर्धरमत्वात् न विशेषगुणोच्छितिस्तदवात् न विशेषगतिर्निष्क्रियस्य नाकारोपरागोच्छितिः क्षणिकत्वादिदोषात् न सर्वोच्छितिरपुरुषार्थत्वादिदोषात् न देशादिलाभोऽपि न भागी योगो भागस्य नाणिमादियोगोऽप्यवश्यं भावित् तदुच्छितेरितरयोगवत् नेन्द्रादिपदयोगोऽपि तद्वत् समाधि सुषुप्ति मोक्षेषु ब्रह्मरूपता द्वयोः सबीजमन्यत्र तद्धतिः द्वयोरिव त्रयस्यापि दृष्टत्वान्न तु द्वौ वासनया आनर्थ्यख्यापनं दोषयोगेऽपि न निमित्तस्य प्रधानाबाधकत्वं न देहमात्रतः कर्माधिकारित्वं वैशिष्ट्यश्रुतेः त्रिधात्रयाणां व्यवस्था कर्मदेहोपभोगदेहोभयदेहाः न किञ्चिदप्यनुशयिनः न बुद्ध्यादिनित्यत्वमाश्रयविशेषेऽपि वह्निव आश्रयासिद्धेश्च योगसिद्धयोऽप्योषधादिसिद्धिवन्नापलपनीयाः न भूतचैतन्यं प्रत्येका दृष्टेः सांहत्येऽपि च सांहत्येऽपि च इति कापिलसांख्यसूत्रपाठे सांख्यदर्शने पञ्चमोऽध्यायः।